उद्धर्चयमघवन्नायुधान्युत्सत्त्वना मामकानां महागुंसे उद्वृत्रहन्वाजिनां वाजिनान्युद्रधाना जयतामेतु घोषः उपप्रेत जयता नरस्तिराप सन्तु बाहवः इन्द्रो न शर्म यच्छत्वनाधृष्या यथा सथा अवसृष्टा परावत शरव्यै ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाहा शर्म यच्छतु।